Srimad Bhagavatam, Canto 10, Chapter number 21, Venugeet. Shri Shukovacha. Ittam sharat swachcha jalam patmakara sugandhina nyavishat vayuna vatam sago gopalakochutaha kusumita vanara jishushmi bringa dvijakulagushta sarasarin mahidram madhupatiravaga charayanga saha pashupala balaschuku javenum tat prajastriya ashrutya venugeetam smarodayam kaschit paroksham krishnasya susakhibhyonvavarnayan tad varnayitum arabdhaah smarantya krishna cheshtitam nashakan smaravegena vikshipta manaso nripa barhapidam natavaravapuhu कर्णयो कर्णिकारं बिभ्रत्वासा कनककपिशं वैजयन्तीं च मालां रन्ध्रान् वेणुरधरसुधया पूरयन् गोपवृन्देर्वृन्द्रारण्यं स्वपदरमणं प्राविशद्गीतकीर्तिः इति वेणुरवं राजन् सर्वभूतमनोहरं श्रुत्वा व्रजा स्त्रिया सर्वा वर्णयन्त्योभिरेभिरे श्रीगोप्योचुः अक्षन्वतां फलमिदं न परं विदामा सख्या पशून् अनुविवेशयतोर्वयस्यै वक्त्रं व्रजेशसुतयोरनुवेणुजुष्टं येर्वा निपीतमनुरक्तकटाक्षमोक्षम् च्यूतप्रवालबर्हास्तबकोत्पलाब्ज मालानुपृक्तपरिधानविचित्रवेषौ मध्ये विरेचतुरलं पशुपालगोष्ठ्यां रङ्गे यथा नटवरो क्व च गायमानौ गोप्यः किम् आचरतयं कुशलं स्म वेणुर्दामोदराधरसुधामपि गोपिकानां भुङ्क्ते स्वयं यदवशिष्टरसं हृदन्यो हृष्यात्वचोश्रुमुमुचुस्तरवो यतार्यः वृन्दावनं सखिभुवो वितनोति कीर्तिं यद्देवकी सुतपदाम्बुजलब्धलक्ष्मी गोविन्दवेणुमनुमत्तमयूरनृत्यं प्रेक्ष्याद्रिसा नवरतान्यसमस्तसत्त्वं धन्या स्म मूढगदयोऽपि हरिण्य एता या नन्दनन्दनमुपातविचित्रवेषम् आकर्ण्यवेणुरणितं सह कृष्णसारा पूजां ददुर्विरचितां प्रणयावलोकैः कृष्णं निरीक्ष्य वनितोत्सवरूपशीलं श्रुत्वा च तत्क्वणितवेणुविविक्तगीतं देव्यो विमानगतया स्मरनुन्नसारा भृश्यात्प्रसूनकबरा मुमुहुर्विनिन्वयः गावश्च कृष्णमुखनिर्गतवेणुगीत पीयूषमुत्थपितकर्णपुटैः पिबन्त्यः शावस्नुतस्तनपया कवलास्मतस्तुर्गोविन्दमात्मनिदृशार्षु कला स्पृशन्त्यः प्रायो बताम्बविहगा मुनयो वनेऽस्मिन् कृष्णे क्षिदं तदुदितं कलवेणुगीतम् आरुह्य ये द्रुमभुजान् रुचिरप्रवालान् शृण्वन्ति मेलितदृशो विगतान्यवाचः नद्यस्तदा तदुपधार्य मुकुन्दगीतम् आवर्तलक्षितमनो भवभग्नवेगाः
आलिङ्गनस्तगिदमूर्मिभुजैर्मुरारेर्गृह्णन्ति पादयुगलं कमलोपहाराः दृष्ट्वा त्वपे व्रजपशून् सह रामगोपैः सञ्चारयन्तमनुवेणुमुदीरयन्तं प्रेम प्रवृत्त उदिता कुसुमावलीभिः सख्युर्व्यदास्ववपुषाम्बुद आदपत्रं पूर्णापुलिन्द्य उरुगाय पदाब्जरागा श्रीकुङ्कुमेन दयिता स्तनमण्डितेन तद्दर्शनस्मररुजस्तृणरूषितेन लिम्पन्त्य आननकुचेषु जहुस्तदादिं हन्ताय मद्रिरबला हरिदासवर्यो यद्रामकृष्णचरणस्पर्शप्रमोदः मानं तनोति सह गो गणयोस्तयोर्यत् पाणीयसूयवसकन्दरकन्दमूलैः गागोपकेरनुवनं नयतोरुदारा वेणुस्वने कलपदे तनुभृष्टुसख्यः अस्पन्दनं गतिमतां पुलकस्तरूणां निर्योगपाशकृतलक्षणयोर्विचित्रम् एवं विधा भगवतो या वृन्दावनचारिणः वर्णयन्त्योमितो गोप्यः क्रीडास्तन्मयतां ययुः हरे कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। श्री वेणुगीत की जय।